अथ सप्तमोऽध्यायः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रय असंशयं समग्रं मा यथा ज्ञास्यसि तच्छृणु। ज्ञानन्तेह सविज्ञानं मिदं वक्ष्याम्यशेषतः यज्ञात्वा निह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमिति स्वन्यां प्रकृतिं विद्वि मे परां जीवभूतां महाबाहु य एदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाण्येत्युपधारय अहं कृष्णस्य जगत् प्रभव प्रलयस्तथा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययो प्रणवः सर्ववेदेषु शब्दखे पौरुषन्दृषु। पुण्यगन्धः पृथिव्याञ्च तेजश्चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्वि पार्थ सनातनं बुद्धिर्मतामस्मि तेजस्तेजस्विनामहं। बलं बलवता चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामचाश्च ये मत्त एवेति तान् विद्वि न त्वहं तेषु ते मयि। त्रिभिर्गुणैर्मयैर्भावे रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमं व्ययम्। दैवी हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते। न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा मायया प्रतज्ञानाम् आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मा जनानो सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽर्थं महं स च मम प्रिय। उदारा सर्व एवैते ज्ञानी त्वामेव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेव सर्वमिति स महात्मा सुदुर्लभ। कामैस्तैस्तैत्र ज्ञाना प्रपद्यन्त्यन्यदेवता तन्तं नियममास्ताय प्रकृत्या नियता स्वया। यो यो यायां तनु भक्त श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विददाम्यहम्। सतया श्रद्धया युक्त तस्याराधा न मीहते लभते च ततः कामान् म एव विहितान्नितान्। अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यते माम बुद्धय परं भावमजानन्तो मामव्ययमनुत्तमम्। नाहं प्रकाश सर्वस्य योगमाया समावृत मूढोऽयं नाभिजानाति लोको मामजमव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मान्तुं वेद न कश्चन। इच्छा द्वेष समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोह सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां त्वेदन्दमोह निर्मुक्ता भजन्ते मां दृढव्रता। जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदु कृत्स्नम् आध्यात्मं कर्म चाखिलम्। साधिभूतादिदैवं मा साधियज्ञं च ये विदु प्रयाणकालेऽपि च मां
ते विदुर्युक्तचेतसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम 7मोऽध्यायः।